रुद्राय ओम नमस्ते रुद्रमहिषभवतो दहिषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः यातगिषस्य पतमा शिवं बभूवते धनुः शिवासरव्यायातपतयानो रुद्रमृडय याते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुपाशन्तमया गिरिशन्तापि चाकशीः यामिषं गिरिशन्तहस्ते विदर्शस्तवे शिवां गिरित्रतां कुरु माहिमुं श्रीपुरुषं जगतु शिवेन वदसा त्वा गिरिशाच्छावदामसि यथा नः सर्विद्यन्तीभ्यश्च वो नमो नमो गणाभ्यस्तृगुं हतीभ्यश्च वो नमो नमो गृच्छेभ्यो गृच्छपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो दधीभ्यो दधेभ्यश्च वो नमो नमो दधेभ्यो दधपतिभ्यश्च वो नमो नमः सेनानीभ्यश्च वो नमो नमस्तक्षभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो अथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमो इषुकृभ्यो धन्वकृभ्यश्च वो नमो नमो स्त्रिभ्यः सुपतिभ्यश्च वो नमः धन्वकृभ्यश्च वो नमो नमो मृगजिभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वनिभ्यश्च वो नमाय च नमो जगन्याय च पुत्न्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो पूर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्षाय च नमः स्रवाय च प्रतिस्रवाय च नमः आसुषेनाय च सुरथाय च नमः सूराय च वविन्दते च नमो वर्मिने च वरूधिने च नमो बिल्मिने च वरूधिने च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो दर्कन्याय च बुद्ध्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो पूर्वर्याय च कल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेनाय च सुरथाय च नमः सूराय च अवभिन्दते च नमो वर्मिने च वरूधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च ओम नमो दुन्दुभ्याय च हनन्याय च नमो दृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेषुदिमते च नमस्तीक्ष्णे च वेचायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च मत्याय च नमः काट्याय च नीत्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः पूप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः साराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः कूप्याय च वत्याय च नमो वश्याय च वत्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च तप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च ओम हरिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तयानो मृडजीवसी इमागुं रुद्राय तवसे कपद्मिने क्षयद्वीनाय प्रभरामहे मतिं यथा नः समसद्विपदे चतुष्पदे विश्वं पुष्कं ग्रामे तस्मिन्नातुरम् पुराणो रुद्रो तनो मयस्कृति क्षयद्वीराय नमसा विधेमते
यच्छं च यो